हरिः ॐ यासवेदते सुनवामसो ममराति यतो निदहाति वेदः कणः पर्षदति दुर्गाणि विश्वानावेव सिन्धुम् दुरितात्यग्निः तामद्विवर्णान् तपसा ज्वलन्तीम् वैरोचनीम् कर्म फलेषु जुष्टा दुर्गाम् देवीगुम् शरणमहम् प्रपद्ये सुतरधितरसे नमः अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुला न उर्वे भवा तोकायतनयाय शय्योः विश्वादिनो दुर्गः जातवेदक्तिन्धुन्ननावा दुरितातिपर्षि अग्ने अत्रिवन्मनता गृणानोऽस्माकम् वोद्यविता तनूनाम् ृतनाजितगम् सहमानमुग्रमग्निगम् हुवेम परमात्तदस्तात् तत्पर्षदति दुर्गाणि विश्वाक्षामद्देवो अधिवृतात्यग्निः तत्नोषि कमेड्यो अध्वरेषु सदार्चहोतानव्यच्च सत्ति स्वाम् चार्दे तनुवम् पित्तय स्वास्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्रविष्णोरनुसञ्चरेम न सत्य पृष्टमभि संवता नो वैष्णवीम् लोक इव मादयन्ताम् ॐ कात्यायनाय विद्महे कन्यकुमारी धीमहि तन्नो दुर्गिप्रचोदयात्।